रै शब्दः। रै शब्दः यः अस्ति सः ऐकारान्तः पुल्लिङ्गो वा स्त्रीलिङ्गो वा उभयत्र शक्यते अस्य शब्दस्य निष्पत्तिः। रै शब्दः। ह्यः अस्माभिः अपरः एकः शब्दः नौ शब्दः स्त्रीलिङ्गः इति उक्तमासीत्। समानः नौ शब्दः औकारान्तः स्त्रीलिङ्गः नौ शब्दः। एतत् स्मरणे स्थापनीयम्। जहां पर लिंग विशेष का निर्देश नहीं है तत्कार्यं सर्वत्र भवति। यत्र विशेषेण लिंग ग्रहणं नास्ति, यथा हाँ कुछ भी होगा। आपको आप कहाँ तक आए हैं अब तक? सखी शब्द। हाँ सखी शब्दे सन्ति चेत् तावता हाँ तस्मात् छसो नः पुंसि एकं सूत्रम् आगतमस्ति। तत्र लिखितं पुंसि। एतत् पुल्लिङ्गे एव कार्यं करोति। तामसिंहसामिनात्स्याः इत्यत्र पुंसि इति नास्ति। इदं सर्वत्र कार्यं कर्तुं शक्नोति। करोति न करोति इति अन्यत्। कर्तुं शक्नोति, सामर्थ्यमस्ति। अतः एव वयं ज्ञानशब्दं यदि अग्रे पठामः तदा ज्ञानेन इति रूपं साधयामः। रामेण ज्ञानेन कोऽपि विशेषो नास्ति। तर्हि अत्र इदानीं नौ शब्दः अस्ति चेदपि कार्यं सर्वं समानम्। तर्हि ग्लौ इत्यस्य स्थाने नौ इति केवलं योजनीयम्। तर्हि एतदेव दृष्ट्वा नौ शब्दं श्रावयन्तु, पश्यामः। तर्हि इदानीं प्रवृत्ताः भवेम रै शब्दे। रै शब्दे विशेषेण एकं सूत्रम् अपेक्षितम्। अन्यत् तु अस्माभिः कर्तुं शक्यते। एकं सूत्रमस्ति रायो हलि। रायः हलि इति छेदः। द्विपदम् एतत् सूत्रमस्ति। तत्र अनुवृत्तिः भवति। अङ्गस्य आ विभक्तौ, अंगस्य इति अधिकारः अस्ति। अष्टन आ विभक्तौ इति आ इत्यनुवर्तते, विभक्तौ इति अपि अनुवर्तते। पुस्तकं नापेक्षितं, इदं दृश्यते खलु अत्र। भवद्भिः एकं सूत्रं सन्धिप्रकरणे पठितमस्ति। एचोयवायावः इत्यस्य अग्रिमं सूत्रं। किं सूत्रम्? एचोयवायावः इति अग्रे तस्य अदर्शनं लोपः इति किञ्चित् तत्र आगतं, तस्य लोपः इति वा तस्य अग्रे अयादेश वा अवादेशविधायकं सूत्रं। वान्तो हि प्रत्यये। सम्यक्। कः अर्थः अस्य? यकारादौ प्रत्यये परे। इतना काफी है हमारे लिए। किमस्ति तत्र? यकारादौ प्रत्यये परे। सूत्रं किम्? वान्तो हि प्रत्यये। छेदः कथं? वान्तः हि प्रत्यये। यु इत्यस्य सप्तमी भवति हि। प्रत्यय शब्दस्य सप्तमी भवति प्रत्यये। तर्हि कः अर्थः स्वीकृतः अस्माभिः? यादौ प्रत्यये। यान्ते प्रत्यये इति न कृतं। किं कृतं? यादौ प्रत्यये। समानरीत्या अत्रापि द्वयं सप्तम्यन्तमस्ति। विभक्तौ इति सप्तम्यन्तमस्ति, हलि इत्यपि सप्तम्यन्तमस्ति। पदद्वयं सप्तम्यन्तं यदि भवति, अर्थात् विशेषणं विशेष्यं च यदि सप्तम्यन्तं भवति, तदा येन विधिस्तदन्तस्य इति सूत्रं कार्यं न करोति। सर्वत्र येन विधिस्तदन्तस्य इति करोति। यथा भवद्भिः सूत्रं पठितं तामसिंहसामिनास्य। तत्र किं लिखितम्? अतः अङ्गात् इति अस्ति। अतः इत्युक्ते अकारान्तम् इति अस्माभिः स्वीकृतम्। अ इत्युक्ते अकारान्तं। परन्तु अत्र अग्रे पूर्वं भवद्भिः यत् सूत्रं पठितं वान्तो हि प्रत्यये।
तत्र हि प्रत्यये इति अस्ति, यान्ते प्रत्यये इति नोक्तम् अस्माभिः। किं स्वीकृतं? यादौ प्रत्यये इति स्वीकृतं। तर्हि एषः विषयः, जब विशेषण और विशेष दोनों सप्तमी विभक्त्यंत रहते हैं तब तदंत विधि नहीं है, तदादि विधि है। किमस्ति? तदादि विधि। तर्हि तदादि विधि इत्युक्ते हलादौ विभक्तौ। हलंत विभक्ति नहीं, क्या होगा? हलादौ विभक्तौ। तर्हि सूत्रार्थ आप निकालिए। रायः, रायः मतलब रयि शब्दस्य किं भवति? आकारः भवति। प्रथमांत आकार है, वही तो आदेश होगा। कदा? हलादौ विभक्तौ। सत्यं वा? तदेव अस्ति एतद् विभक्ति निर्देशः। रायः अङ्गस्य हलि विभक्तौ आ इति भवति। तदेव वृत्तौ किं लिख्यते? रयि शब्दस्य आकारः अन्तादेशः स्यात् हलादौ विभक्तौ। सुलभमस्ति। अन्तादेशः इति कथम् आगतम्? अन्त इति शब्दः कथम् आगतः? ठीक है, जहां जहां प्रथमा विभक्ति है उसको शायद आदेश मानते हैं। ये अंत शब्द कहां से आ गए इत्युक्ते तत्र एकं सूत्रम् अस्माभिः पठितमस्ति परिभाषा प्रकरण। अलोन्त्यस्य यत्र षष्ठी अस्ति तत्र परिभाषा उपस्थिता भवति अलोन्त्यस्य। अत्र षष्ठी अस्ति रायः इति, तर्हि रायः अन्त्यस्य। तर्हि रयि शब्दस्य यः ऐकारः तस्य किं भवति? आकारः भवति। कदा? हलादौ विभक्तौ। उदाहरणं किम् उदाहरणं भवतु? रयि इति अस्ति, अस्तु भ्यां प्रत्ययं स्वीकुर्मः। भ इति कश्चन हलादि हलवर्णः, भ्याम् इति हलादि प्रत्ययः। हलादिः इत्युक्ते हल आदौ यस्य प्रत्ययस्य। तर्हि जिस प्रत्यय के पहला वर्ण हल हो, तर्हि अत्र भ्याम् इत्यत्र भकारः हल वर्णः प्रथमम् अस्ति। अतः किं करणीयं? रयि शब्दस्य ऐकारस्य आकारादेशः करणीयः। तर्हि किं भवति? ऋ ऐ भ्याम्, ऐकारस्य आ ऋ आ भ्याम् राभ्याम् इति रूपं सिद्ध्यति। एकमेव विशेषकार्यम् इदमेव अस्ति। सत्यं वा? ऐकारस्य स्थाने आकारादेशः जातः, राभ्याम् इति रूपं सम्पन्नम्। तर्हि यत्र यत्र हलादि विभक्तिः लभ्यते सर्वत्रापि किं करणीयम्? आ इति आदेशः करणीयः। तो इतना ही है, बाकी ज्यादा कुछ नहीं है। सामने व्यंजन वर्ण है तो रा रहेगा, व्यंजन वर्ण नहीं है तो रायु रहेगा। रायु इति किमर्थम्? अजादि प्रत्ययः अस्ति चेत् एचो एव आयावः। हलादि प्रत्ययः अस्ति चेत् रा। सम्यक् वा? सुलभमस्ति। यदि अग्रे भ अथवा सु एवं प्रत्ययाः सन्ति तर्हि किं करणीयं? रा इति प्रकृतिः। यदि पुरतः औ प्रत्ययः अस्ति, अम् प्रत्ययः अस्ति तर्हि पूर्वं रायु। रायु इति किमर्थम्? एचोयव आयावः। तर्हि सु प्रत्ययः अस्ति चेत् किं रूपं? प्रथमा एकवचने, प्रथमा एकवचनं किं करणीयं? रा। राह इति प्रथमा एकवचनं। किमर्थं? सु इति अयं व्यञ्जनवर्णः। सत्यं वा? हलादि प्रत्ययः अस्ति, अतः हलादौ प्रत्यये परतः आकारः अन्तादेशः। तर्हि ऋत्वं विसर्गः राः। अग्रे द्विवचनं रा औ एचोयवायावः रायु औ रायो। जस् रायः, अम् रायम् औ रायो शस् रायः, ता रायाभ्याम् राभ्याम्, अग्रे भिस् राभिः। एवं तर्हि सप्तमी एकवचने रा सु इत्यवस्थायां सप्तमी बहुवचने
रायि रायोः सप्तमी बहुवचने किं करणीयं रासु या राशु दन्त्यः आदेशप्रत्ययो इति न कुर्मः कुर्मो वा न रासु किमर्थम् आकारः इण् नास्ति इण् इत्युक्ते स्वरवर्णेषु आकारः एकः नास्ति सर्वे सन्ति अन्ये तर्हि इण् नास्ति अतः शब्दमपि नास्ति रासु तदेव लिखितमस्ति पश्यतु सम्यक् अस्ति वा इति एवमेव एषा एव रूपसिद्धिः अग्रे रायौ संबोधनेपि हे राह इत्येव ततः अग्रे अं चेत् रायं राया राभ्यां रैभ्यां नास्ति राभ्याम् अग्रे राभिः रासु अन्यत्र कुत्रापि विशेषो नास्ति न किञ्चित् एतावत् जानीमश्चेत् समाप्तं तर्हि किं सूत्रमस्ति रायो हलि रै शब्दस्य आकारः अन्तादेशः भवति कदा हलादो विभक्तौ सम्यक् अस्ति तर्हि एतावता रै शब्दः समाप्तः एतावदेव अस्ति तर्हि एतद् दृष्ट्वा भवन्तः रै शब्दं पुनरेकवारं पूर्णतया श्रावयन्तु इदं नास्ति इदं सुलभमस्ति इदं दृष्ट्वा श्रावयन्तु अत्र अवगम्यते यत्र वर्णितमस्ति तत्र आकारः यत्र वर्णनं नास्ति तत्र आकारः न भवति इदम् अत्र दृष्ट्वा इदानीं श्रावयन्तु तर्हि अयमेकः सुलभः शब्दः रै शब्दः तत्र भवतां पुस्तके अयमेकः एव ऐकारान्तशब्दः उल्लिखितः तर्हि औकारान्तः समाप्तः ईकारान्तः समाप्तः ततः पृष्ठे आगच्छामश्चेत् शब्दः अस्ति ओकारान्तः ओकारान्तः पुल्लिङ्गशब्दः दीक्षितेन्द्रेण गो शब्दः शब्दः अस्ति गो शब्दः लिङ्गद्वयेपि अस्ति स्त्रीलिङ्गेपि अस्ति पुल्लिङ्गेपि अस्ति रूपे भेदो नास्ति समानमेव रूपम् उभयत्रापि भवति तर्हि तत्र सूत्रमस्ति गोतोणित् गोतः नित् इति छेदः नित् इत्यस्य नकारः इत् यस्य सः नित् इत्यर्थः तर्हि नकारः इत्संज्ञकः यस्य सः भवति नित् तर्हि नकारः इत्संज्ञकः कुत्र भवति यथा अण् प्रत्ययः अस्ति तत्र नकारः इत्संज्ञकः भवति ण्यत् प्रत्ययः अस्ति तत्रापि नकारः इत्संज्ञकः अस्ति परन्तु सु औजस् इत्यादिषु कोऽपि नकार इत्संज्ञकः प्रत्ययः नास्ति तर्हि कश्चित् आगतः मार्गे कोई आया उनको मैंने शादी भी नहीं हुई है उस समय में अगर मैं किसी को दिखाते हुए ये मेरा बेटा है ऐसे अगर मैं बताऊंगा इसका अर्थ क्या निकलेगा मिथ्या इति न तद्वत् इत्यर्थः भवति पुत्रः नास्ति अयं यतोहि अस्य विवाहः एव न जातः तर्हि पुत्रवत् सादृश्यं केवलं 100% नास्ति
90% स्वीकर्तुं शक्यते। बाद में जब खेत वगैरह जब हिस्सा होगा, बिटवाना क्या बोलते हैं उसको, बंटवारा, हाँ, उसमें उसका हकदारिता नहीं है, कुछ नहीं मिलने वाला। फिर भी तद्वत् इति, तद् अत्रापि केऽपि प्रत्ययाः नितः न सन्ति, अथापि वदामः नित् इत्युक्ते निद्वत्। कः अर्थः? निद्वत्। यथा तत्र कश्चन राजा वदति, सेनाधिपति को दिखाते हुए राजा बोलता है ये मेरा आत्मा है, हाँ? मम आत्मा भद्रसेनः इति वाक्यम्। भद्रसेनः इति कश्चन सेनाधिपतिः। राज्ञः आत्मा भद्रसेनः भवति वा? न भवितुं शक्नोति। राज्ञः आत्मा तस्य शरीरे एव अस्ति। तर्हि किमर्थं राज्ञः आत्मा भद्रसेनः? आत्मवत्, मतलब जो राजा का काम है वो सारा काम, मतलब भोजन नहीं, जो बाहर का जो भी काम रहेगा वो सब ये भद्रसेन जो है सह करोति, सर्वं निर्वहति। राज्ञः अभावे, राजा क्वचित् अन्यत्र गतः चेत् राज्यस्य रक्षणम् अयं भद्रसेनः करोति। तर्हि राज्ञः कार्यं करोति, अतः अयम् आत्मवत्, अयम् आत्मवत्। तर्हि अयं निद्वत् इत्युक्ते जहां नित्य रहता है वहां जो काम करना चाहिए हमें, वो काम यहाँ पर होगा। नित न आगच्छति, निति सति यत् कार्यं तत् कार्यं भवति इति अर्थः। कदा कुत्र किम् इति पश्यामः। एतावदत्र अनुवर्तते। अंगस्य सर्वनामस्थानं गोतः नित्, एतावन्ति पदानि लब्धानि। तत्र गोतः इति अस्ति, नित् इत्यपि अस्ति। अंगस्य सर्वनामस्थानम् इति अनुवर्तते। तर्हि गो इति अंगम, गोतः अंगस्य, उन दोनों के पास साथ एक ही विभक्ति है तो संबंध बनेगा। अनन्तरं सर्वनामस्थानम् इति प्रथमान्तम् अस्ति, नित् इत्यपि प्रथमान्तम् अस्ति। सर्वनामस्थानम् इति प्रथमान्तम्, नित् इत्यपि प्रथमान्तम्। समान विभक्ति जहां है उन दोनों का विशेषण विशेष्य भाव। जो संज्ञा सूत्र है वहां सदैव प्रथमा विभक्ति रहती है, पूरा सूत्र जो संज्ञा सूत्र रहता है। जैसे वृद्धि आदि, वृद्धि इति प्रथमा, आदि प्रथमा। सखी शब्दः पठितश्चेत् अपृक्त एकाल प्रत्ययः इति पठितं स्यात्। अपृक्तः प्रथमा, एकाल प्रत्ययः इति प्रथमा, सर्वं प्रथमा। एवं अन्यत्र अन्यत् किं पश्यन्ति, सुप्तिङन्तं पदम्, सुप्तिङन्तम् इति प्रथमा, पदम् इति प्रथमा। तर्हि अत्रापि किमस्ति, एतयोर्मध्ये प्रथमा सर्वनामस्थानं नित्। तर्हि कः अर्थः, सर्वनामस्थानं नित् संज्ञं भवति इत्यर्थः। सर्वनामस्थानं नाम एतदेकं पश्यामः, सूत्रार्थम् आदौ पश्यामः। सर्वत्र निद्वद्भावः नास्ति। भवद्भिः पठितं सख्युरसम्बुद्धौ इत्यत्र। सख्युरङ्गात् परं सम्बुद्धिवर्ज्यं सर्वनामस्थानं निद्वत् स्यात्। वहाँ असम्बुद्धौ है, यहाँ वो नहीं है। अतः अत्र किं भवति, गोः अंगात् परं सर्वनामस्थानं निद्वत् स्यात्। तो नित्य होने से क्या काम होता है, क्या किया आपने वहाँ? पदावृद्धि, हाँ, अंगस्य वृद्धि, उपधावृद्धि न। पश्यामः, तत् लिखितमस्ति अत्र। अस्तु, निद्वत् इति अयमेकः अतिदेशः। इदं किं सूत्रम्? अतिदेशसूत्रम्। यथा पूर्वत्र सिद्धमिति सूत्रमस्ति, तद् असिद्धत्व अतिदेशसूत्रम्। असिद्धम् इत्युक्ते जातमपि कार्यं नास्ति इति वत् भाति, तद् अत्र निद्वत् भवति।
निति यत् कार्यं तत् कार्यम् अत्रापि करणीयं। किं कार्यम्? अजोन्निति इति कार्यं। निति निति अचः वृद्धि। अचः इत्युक्ते नहीं, अचः इसका अर्थ क्या है? स्वरवर्णाः सर्वे अज। तर्हि अत्र प्रकृते कः वर्णः? ओकारः स्वरवर्णः। सम्यक् वा? तस्य किं करणीयं? वृद्धि। वृद्धिः इत्युक्ते वृद्धिः इत्युक्ते वृद्धि मतलब क्या करना है मुझे यहाँ? हाँ, ओकारस्य स्थाने औकारः करणीयः। तर्हि इतः परम् अयं शब्दः भवति गौ शब्दः। गो शब्द नहीं है, गौ शब्दः भवति। कुत्र? सर्वनामस्थाने। सर्वत्र नास्ति, सर्वनामस्थानेषु किं भवति? गौ शब्दः भवति। तर्हि सर्वनामस्थानं नाम किम्? इदमस्ति सर्वनामस्थानं। सु औजस् अम् औट् इति पर्यन्तम्। तत्र सम्बोधनमपि अस्ति सर्वनामस्थानं। सुट् अनपुंसकस्य, सुट् अनपुंसकस्य। नपुंसक भिन्नमस्ति, पुल्लिङ्गः अयं शब्दः। अतः पुल्लिङ्गे स्त्रीलिङ्गे गोशब्दस्य अग्रे सु औजस् अम् औट् इति सर्वं किं भवति? सर्वनामस्थानं भवति। सुट् नाम किमेतत्? सुट् प्रत्यय। हाँ? सुट् प्रत्यय नहीं है। सुट् क्या है? उसको कुछ है, उसका कुछ नाम है, वो तो हम दे रहे हैं। हाँ? आपने दूसरा सूत्र कौन सा पढ़ा था सिद्धांत कौमुदी में? सिद्धांत कौमुदी का दूसरा आदिरन्त्येन संहिता। इस सूत्र से क्या होता है? प्रत्याहार। तो ये क्या है? ये प्रत्याहार है। अयम एकः प्रत्याहार। कैसे किया हमने फिर ये प्रत्याहार? हाँ, हाँ, तर्हि अन्त्येन इता टकारेण सहितः आदि। आदि कः? सु। मध्यगानां औ जस् अम् एते औ एतेषां स्वस्य सु इत्यस्य च संज्ञा भवति। तर्हि सुट् मतलब सु औजस् अम् औट्। सत्यं वा? सूत्र है उसके लिए। क्या सूत्र है? आदिरन्त्येन सहेता। किं करोति? आदिरन्त्येन सहेता प्रत्याहारं करोति। कहाँ लिखा है? आदिरन्त्येन सहेता इस सूत्र से प्रत्याहार बनता है। कहाँ लिखा है? कहाँ लिखा है? प्रत्याहार शब्देन व्यवह्रियन्ते। पाणिनि जी का संज्ञा नहीं है ये। प्रत्याहारः इति पाणिनेः संज्ञा नास्ति। परन्तु संक्षेपकरणं यत्र क्रियते तत् सामान्यतः प्रत्याहारः इति शब्देन उच्यते। प्रत्याह्रियन्ते, संक्षिप्यन्ते वर्णाः यत्र इति प्रत्याहारः। उसका व्युत्पत्ति ही वैसी है। अतः संक्षेपकरणेन प्रत्याहारः। तर्हि अन्तेन इता सहितः टकारेण सहितः आदिः सु इत्ययं मध्यगानाम् औ जस् अम् औ इत्येतेषां स्वस्य सु इत्यस्य च किं भवति? संज्ञा भवति। मतलब अभी सुट् एक संज्ञा है। सुट् संज्ञा है। संज्ञी क्या है फिर? संज्ञी है सु औजस् अम् औ। सम्यक् वा? यथा माहेश्वर सूत्रे अ इति संज्ञा। अ इति संज्ञा। संज्ञी कः? अकारस्य 18 भेदाः। सम्यक् वा? अकारस्य 18 भेदाः संज्ञिना। सम्यक्। एवं अन् इति संज्ञा। संज्ञी कः? अ इ उ इति संज्ञी। तथा अत्रापि सुट् इति संज्ञा। संज्ञी कः? अम् औ। तर्हि ये सामने जब रहता है
तब गो शब्द को वृद्धि निद्वत् भाव से वृद्धि। एते प्रत्ययाः नितः भवन्ति। यहाँ लिखा एते प्रत्ययाः सन्ति चेत् नित् प्रत्ययः अस्ति इति भावितव्यम्। हाँ, इसमें कहीं पे भी नकार संज्ञक नहीं है, फिर भी हमें इसको नित मानना चाहिए। इति वदति किम सूत्रम गोतो नित। किम सूत्रम हाँ गोतो नित। तर्हि किं कुर्मः समाप्तम्। गो शब्दः अस्ति, सु इति प्रत्ययः, सु प्रत्ययः अस्ति चेत् निद्वत् कार्य। निति में क्या कार्य काम होता है? अचोन्यनिति सूत्र से वृद्धि। सूत्र हमने पहले लिखा था, अचोन्यनिति सूत्र से वृद्धि। वृद्धि मतलब ओकार का औकार। औ सु गौ सु ऋत्वम निसर्गः गौः। ठीक है, हाँ औ प्रत्यय आ गया, गो औ। आदौ किं कर्तव्यं? वृद्धि। नित्वद्भावः वृद्धि। गौ औ। एचो एवायावः गावौ औ गावौ। जैसे द्यावो बनाया वैसे ही गावौ। जस प्रत्यय गो जस गो अस। अग्रे नित्वद्भावः अचोन्यनिति गौ अस् एचो एवायावः गावः। सम्यक् अस्ति? अग्रे अग्रे क्लेशः अस्ति। देखिए यहाँ पे हमने जो किया वही है। संबोधन में भी हे गौहु, हे गौहु। आपने हे राम पढ़ा था, वहां क्या किया हमने? एंग ह्रस्वात् समुद्धे। गो शब्द का जो ओकार है वो एंग है। वृद्धि करने के बाद औकार एंग नहीं है। वृद्धि करने के बाद औकार एंग नहीं है, अतः समुद्धि का लोप भी नहीं है। अतः हे गौहु। अग्रे किं कुर्मः? अग्रे अस्ति अम प्रत्यय। इसके हिसाब से चलेंगे तो गावम रूप बनेगा। रूपम अपेक्षितम गाम इति। तदर्थम सूत्रमस्ति औतों शसो। द्वितीयं सूत्रमस्ति औतों शसो। औतः आ ओतः अम शसो। तीन पद है। आ ओतः अम शसो इति त्रीणि पदानि सन्ति। आ ओ मिलकर औ ही बनेगा, इसीलिए औतों शसो। तर्हि अत्र अनुवृत्तिरस्ति। ये संधि सूत्र है एक्चुअली। सत्यतः इदं संधि सूत्रम अस्ति, क्योंकि ये कहाँ है? जहां गुण संधि है, जहां वृद्धि संधि है, वहां है। हाँ, क्योंकि एक पूर्वपरयोः इस सूत्र का अधिकार कहाँ है? संधि में है। षष्ठाध्याय। तो ये भी वहीं पे है। तर्हि ओतः जो ओकारांत रहता है, अगर तस्य अग्रे अम तथा शस भवति चेत् तदानीं पूर्वपरयोः स्थाने आकारः भवति। जैसे हमने गुण किया, अकार इकार के स्थान पे एक किया, वैसे ही यहाँ ओकार और अकार के स्थान पे क्या करना होगा? आकारः करणीयः। किं करणीयम्? आकारः। तर्हि एकः पूर्वपरयोः अचः अंशसोः ओतः इति वर्तते। तर्हि पूर्वपरयोः स्थाने किं भवति? आ इति आदेशः भवति। कः आदेशः? आ इति आदेशः। तर्हि कयोः स्थाने? अत्र उदाहरणं पश्यामः। यथा ओकारात् अंशसोः अचिपरे आकारः एकादेशः। एकादेश का मतलब भी वही हुआ, दो जगह पे आएगा तो सत्यमस्ति। यतः पहले हमने क्या किया था? रायोहली में वहां एकादेश नहीं बताया गया है, अतः वहां क्या हुआ? अंतादेश हो गए। अत्र किं लिखितमस्ति? एकादेशः इति पदमस्ति। अतः किं करणीयं? द्वयोः स्थाने करणीयम्। तर्हि कथं कुर्मः? ओ पुनः अ इति मिलित्वा आ इति रूपं भवति। ओ अ मिलित्वा किं भवति? आकारः भवति। तर्हि भवन्तः आदौ किञ्चित् पश्यन्तु। ओतः इति पञ्चमी। पञ्चमी यत्र अस्ति तत्र तस्मात् उत्तरस्य कार्यं। षष्ठ्यां पञ्चम्यां च एकः विशेषः अस्ति।
एतत् त्यजन्तु अत्र पश्यन्तु इदमेकं विशिष्टं कार्यम् अत्र अपेक्षितम् ये आप कहाँ पढ़ेंगे हरि शब्द में पढ़ेंगे हरे पढ़ा भी होगा हाँ सखी शब्द तक आ गए तो हो गया होगा हाँ इदम पूर्ण रूप विधायक एक पदांतादति जैसे है उसी के आगे नसी नसो यदि तद्वत् ओकारस्य अग्रे अकारः अस्ति चेत् सब जगह पे नहीं नसी नसोः अकारः अस्ति चेत् नस और नसी इन प्रत्ययों का आकार रहेगा तो पूर्व रूप करना पड़ेगा गोहो ये आप पहले ही सीख चुके होंगे हाँ पूर्व रूपम एकादेश तर्हि टा इत्यादो गवा गोभ्याम गौ नहीं गोभिः गवे तत्र दोषः अस्ति